शाब्दी भावना विषये पठनीयम्। स एव लिङ् प्रत्ययः इति आरभ्यते। सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरीं गुरुम् अधिगतार्थं। स एव लिङ् प्रत्ययः लिङ्त्वावच्छेदेन शब्दभावनां प्रेरणाख्याम् अभिधत्ते। तस्यैव लिङ् प्रत्ययस्य शब्दभावना अर्थः। लिङ्त्वावच्छेदेन नाम लिङ्त्वेन रूपेण आख्यातत्वेन रूपेण अर्थभावनार्थः, लिङ्त्वेन रूपेण शब्दभावना लिङ् प्रत्ययस्य अर्थः। तस्याः प्रेरणा इति अन्यः शब्दः। शाब्दीभावना, प्रेरणा, प्रवर्तना इत्यादि, नियोगः इत्यादि पर्यायशब्दाः। लोकेऽपि गामानय इति आचार्यवाक्यश्रवणानन्तरम् अयमाचार्यः मां गवानयने प्रेरयति इति प्रेरणाख्यव्यापारं ज्ञात्वा एव शिष्यः गवानयने प्रवर्तते इति अन्वयव्यतिरेकाभ्यां प्रेरणाज्ञानं प्रवृत्तिकारणं। लोके पश्यन्तु, कश्चन आचार्यः गामानय इति उक्तवान्। शिष्यः किं वाक्यं श्रुत्वा अवगच्छति, अयं मां प्रेरयति इति उच्यते किल। तर्हि प्रेरणा इति कश्चन धर्मः आचार्यस्य निकटे वर्तते। आचार्यस्य वा यजमानः किं स्वामी इति उच्यते। भृत्यस्य निकटे स्वामी वदति गामानय इति रीत्या आचार्यः शिष्यः इति अत्र दत्तं। तर्हि तस्य यः प्रेरकः, यः आज्ञां ददाति, तस्य आत्मनि कश्चन धर्मः वर्तते। तस्य धर्मस्यैव प्रेरणा इति नाम। सः धर्मः एव शाब्दीभावना इति शब्देन अत्र उच्यते। शाब्दीभावना इति शब्देन कः धर्मः उच्यते? आचार्यस्य निकटे, आचार्यस्य आत्मनि अयम् अस्मिन् कार्ये एतत् कार्यम् अयं करोतु इति कश्चन अभिप्रायः वर्तते किल। सः अभिप्रायः एव शाब्दीभावना इति शब्देन उच्यते। प्रेरणा, प्रवर्तना, विधिः, आज्ञा इत्यादि शब्देन एतदेव उच्यते। अवगतं वा? पश्यतु, लोके लिङ् पदश्रवणोत्तरम् एवम् अवगच्छति। इदानीं गुरु आचार्यः शिष्यस्य निकटे किम् उक्तवान्? गाम् आनय इति लिङ् पदप्रयोगं कृतवान्। लिङ् नाम लोटेव, आनय इति लोटेव, किन्तु लोटपि लिङ् धर्मः, प्रवर्तना इति धर्मः एव अत्र वर्तते। अस्तु, इदानीं सः आचार्यः लिङ् पदयुक्तं, लिङ् प्रत्यययुक्तं वाक्यं वदति। लिङ् प्रत्ययसहितं वाक्यं गामानय इति वदति। तेन किम् नाम तादृशं वाक्यं श्रुत्वैव छात्रः अथवा शिष्यः अवगच्छति, अयं मां प्रेरयति। कदाचित् लिङ् प्रत्ययरहितं वाक्यं वदति इति चिन्तयामः। आचार्यः गाम् आनयति इति वदति। किमिति? गाम् आनयति इति एतद्वाक्यं श्रुत्वा शिष्यः अयं मां प्रेरयति इति न अवगच्छति। कश्चन गाम् आनयति, तद्विषये सः बोधयति माम् इति चिन्तयति। अस्तु, कः गाम् आनयति, कीदृशीं गाम् आनयति इत्यादि रीत्या अनन्तरं कथारूपेण श्रोतुं तु शक्नोति। किन्तु गाम् आनय इति वाक्यं श्रुत्वा झटिति सः उत्थाय कार्यार्थं प्रवर्तते। अनेन अन्वयव्यतिरेकाभ्याम् इति। अन्वयः नाम भावः, व्यतिरेकः नाम अभावः। अन्वयव्यतिरेकाभ्यां विषयाणाम् अवगमः भवति लोके। लोके अन्वयेन व्यतिरेकेण च बहवः विषयाः अवगम्यन्ते। इदानीम् एतत् मोबैल् केमरा रूपेण कथम् उपयोक्तव्यम् इति मया पूर्वं न ज्ञातम्। अन्वयव्यतिरेकेण कश्चन प्रकारः अवगतः, येन इदानीम् इदं केमरा रूपेण उपयोक्तुं शक्यते इति अवगमः जायते। कदाचित् एवं करोमि, अन्यत् साफ्ट्वेर् इन्स्टाल् करोमि, कदाचित् डिलीट् करोमि, एवम् अन्वयः, भावः, अभावः इति पुनः पुनः परिवर्त्य कृत्वा किञ्चित् अवगम्यते किल लोके। लोके एवमेव ज्ञानस्य न, विषयाणाम् अभावेन। ज्ञानमपि विषये एव, विषयस्य, पदस्य,
पदपदार्थज्ञानम् अन्वयव्यतिरेकेण अवगम्यते। पदस्य अयमर्थः इति अन्वयव्यतिरेकेण अवगम्यते। पश्यतु, गामानय इति गोशब्दमपि कश्चन न जानाति, आङ्पूर्वक नी धातोः कः अर्थः न जानाति। एवं रीत्या कश्चन अस्ति, सः बालः, कश्चन वदति गामानय इति। श्रोता यः भृत्यः सः गामानयति, ओ गामानय इत्युक्ते इदं कर्तव्यम्। अग्रिमदिने अश्वमानय इति वदति, अन्यत् प्राणी आगच्छति, ओ आनय इत्युच्यते चेत् एवं कर्तव्यं, गाम् अश्वम् इति उच्यते चेत् अन्यत् प्राणी अर्थः, गोशब्दस्य प्राणिः अर्थः अश्वशब्दस्य च इति। अनन्तरं व्यतिरेकेन पश्यतु, अश्वमानय इति वाक्ये गोशब्दस्य व्यतिरेकः अभावः वर्तते। तेन अन्वयव्यतिरेकेण गोशब्दस्य अयं प्राणिविशेषः अर्थः इति, अश्वशब्दस्य अन्य एव प्राणिविशेषः अर्थः इति व्यतिरेकेण अवगतवान्। उभयत्रापि आनय आनय इति भावः सत्वम्, एक एव शब्दः उपयुक्तः, क्रिया च एकविधा एव क्रिया भृत्येन अनुष्ठीयते इति कृत्वा आनयन धातोः क्रिया अयं क्रियाविशेषः अर्थः इति अवगच्छति। भाषाम् एवमेव वयम् अवगच्छामः। अहम् अनन्तरम् आगच्छामि इति कश्चन वदति, अनन्तरम् आगच्छामि इति यः वदति सः बहिर्गच्छति इति बालकः अवगच्छति। अवगतं किल? एवं रीत्या भाषाज्ञानम् इत्यादिकम् एवमेव अन्वयव्यतिरेकेण जायते। विषयाणां कार्यकारणभावः अन्वयव्यतिरेकेण ज्ञायते। यथा मया उक्तम्, एतद् उपयुज्यते चेत् इदं कार्यं सिद्ध्यति। घटः कपालः, तन्तवः पटः, तन्तून् उपयुज्य कार्यं क्रियते चेत् पटः उत्पद्यते, तन्तूनाम् अभावे पटः नोत्पद्यते, तर्हि तन्तुपटयोः कार्यकारणभावः वर्तते, अन्वयव्यतिरेकेण इति उच्यते। तथा च लिङ्घटितवाक्यं शृणोति चेत् प्रवर्तना ज्ञायते, अयं मां प्रवर्तयति। लिङ् विना केवलम् आनयति इति वाक्यं वदति चेत् सः प्रेरयति इति न अवगच्छति, तर्हि प्रेरणा लिङ्पदस्य अर्थः इति अवगम्यते। लोके गामानय इति आचार्यवाक्यश्रवणानन्तरम् अयमाचार्यः मां गवानयने प्रेरयति इति प्रेरणाख्यव्यापारं, व्यापारः नाम कश्चन आत्मनि धर्मविषय अभिप्रायविशेषः वर्तते। यः आज्ञां ददाति तस्य आत्मनि अयम् एतत् कार्यं कुर्यात् इति कश्चन अभिप्रायः वर्तते खलु, सः अभिप्रायः एव प्रेरणाख्यव्यापारः इति उच्यते। ज्ञात्वैव शिष्यः गवानयने प्रवर्तते इति अन्वयव्यतिरेकाभ्यां प्रेरणाज्ञानं प्रवृत्तिकारणं। प्रेरणाज्ञानस्य च अन्वयव्यतिरेकाभ्यां लिङ्गादिश्रवणजन्यत्व अवधारणा। लिङ् पदमस्ति इत्येव निर्बन्धो नास्ति, कदाचित् एवम् उच्यते, कश्चन जलम् आनयति किल, अतः पदेन प्रेरणा तु केनचित् प्रकारेण ज्ञातुं शक्यते, किन्तु यत्र वाक्येन प्रेरणा अस्ति तत्र लिङ् पदं लिङ् लोट् तव्यत् किमपि लिङ् इति उपलक्षणं लिङ्गेव भवेत् इति न। गौः आनेतव्या इत्यपि आज्ञां दातुं शक्यते, आनयतु इति लोट् प्रत्ययम् उक्त्वापि साधयितुं शक्नोति कार्यं। प्रेरणाज्ञानस्य च अन्वयव्यतिरेकाभ्यां लिङ्गादिश्रवणजन्यत्व अवधारणात् लिङ्गादेः प्रेरणायां शक्तिः, शक्तिः नाम पदपदार्थसम्बन्धः, अस्मात् पदादयमर्थो बोद्धव्य इति ईश्वरसङ्केतशक्तिः इति पठितं किल, पदपदार्थसम्बन्धः शक्तिः। तर्हि लिङ् शब्दस्य प्रेरणायां शाब्दीभावनायां शक्तिः वर्तते, लोके गृह्यते इति वेदेपि तत्रैव शक्तिकल्पना औचित्यात्। लोके लिङ् शब्दस्य प्रेरणायां शक्तिः, वेदे स्वर्गकामो यजेत इति लिङ् वर्तते। तर्हि प्रेरणा खलु उच्यते, लोके यः अर्थः लिङ् शब्दस्य अवगतः स एव अर्थः वेदेपि स्वीकर्तव्यः, नो चेत् किं लोकविरुद्धः अन्य एव अर्थः स्वीक्रियते चेत् अस्माकं वेदेन अवगमः एव न भवति। अतः शाब्दीभावना लिङ्गः अर्थः तद् लोकेपि वेदेपि समानमेव। इयांस्तु विशेषः, कश्चन विशेषः वर्तते लोकवेदयोः,
लोके गवानयनादि प्रवृत्ति अनुकूलः, प्रवृत्ति अनुकूल नाम कारणीभूतः इत्यर्थः, प्रेरणाख्यः व्यापारः। पश्यतु, गुरुः प्रेरयति, शिष्यः प्रवर्तते, प्रवृत्तिं करोति। गामानय इति प्रेरयति, गवानयने प्रवृत्तिं करोति शिष्यः। तैः प्रेरणा शाब्दी भावना गुरोः आत्मनि वर्तते। प्रवृत्तिः, इयं प्रेरणा शिष्ये या प्रवृत्तिः उत्पद्यते, प्रेरणा प्रवृत्तिः उत्पद्यते, तादृशप्रवृत्तेः कारणं गुरोः आत्मनि प्रेरणा वर्तते। अयं वदति चेत् प्रवर्तते, अयं न वदति चेत् न प्रवर्तते किल। अतः शिष्ये प्रवृत्तिः या उत्पद्यते लिङ्गवाक्यं श्रुत्वा, तादृशप्रवृत्तेः, शिष्यनिष्ठप्रवृत्तेः, शिष्ये या प्रवृत्तिरुत्पद्यते तस्याः प्रवृत्तेः कारणं गुरौ कश्चन अभिप्रायः, शाब्दीभावना, प्रेरणा वर्तते। तर्हि प्रवृत्ति अनुकूलव्यापारः प्रेरकनिष्ठः इति अवगम्यते। प्रेरकः नाम यः आज्ञां ददाति, अन्यनिष्ठा, एवं यः प्रवर्तते तदन्यनिष्ठा प्रेरक, अन्यशब्देन प्रेरकः एव स्वीकर्तव्यः, यः कश्चन अन्यः इति न। प्रेरकपुरुषनिष्ठाः कश्चन व्यापारविशेषः, धर्मविशेषः इति पर्यन्तम् अवगम्यते। लोके गवानयनादिप्रवृत्त्यनुकूल, गवानयनप्रवृत्तिः शिष्यस्य निकटे जायते, तादृशप्रवृत्त्यनुकूलः प्रेरणाख्यः व्यापारः, प्रेरणा इति नामकः कश्चन व्यापारः वर्तते किल। लोके प्रयोक्तृपुरुषगत अभिप्रायविशेषः, प्रयोक्ता नाम यः प्रयोजयति, शब्दं वदति वा, लिङ् शब्दं प्रयुङ्क्ते, तादृशप्रयोक्तृपुरुषगत अभिप्रायविशेषः। पुरुषे कश्चन अभिप्रायः वर्तते, अयम् एतत् कार्यं कुर्यात् इति। वेदे तु प्रयोक्तृपुरुषाभावात् वेदशब्दान् कः प्रयुङ्क्ते, न, वयमेव अध्ययनं कुर्मः, अतः प्रयोक्तृपुरुषः नास्ति। वेदः केनचित् पुरुषेण न निर्मितः, वेदः पुरुषेण न उत्पादितः, अनादिपरम्परया सः नित्यः वेदशब्दः, पुरुषेण निर्मितश्चेत् अनित्यः इत्यर्थः, तथा न, अनादिपरम्परया अस्ति इति। प्रयोक्तृपुरुषाभावात् लिङ्गादिशब्दनिष्ठ एव सः इत्यङ्गीक्रियते, लिङ्गादिशब्दे एव सः धर्मः वर्तते इति अङ्गीक्रियते। अत एव शब्दनिष्ठव्यापारत्वात् शाब्दीभावना इत्युच्यते। शब्दनिष्ठव्यापारः इति कृत्वा तस्य शाब्दीभावना इत्यर्थः। यागहोमादिविषयकप्रवृत्तिहेतुत्वात्, प्रवृत्तिं प्रति हेतुः इत्युक्ते अस्मासु यागहोमादिषु प्रवृत्तिः जायते, तादृशप्रवृत्तेः कारणम् अनुकूलव्यापारः इति कृत्वा प्रेरणा, प्रवर्तना इति च उच्यते। यागहोमादिविषयकप्रवृत्तिहेतुत्वात्, प्रवृत्तिकारणत्वात् प्रवर्तना, प्रेरणा इति च उच्यते। सैषा शाब्दीभावनापि अंशत्रयविशिष्टा। शाब्दीभावनायाः अंशत्रयं, साध्यं साधनम् इति कर्तव्यता सर्वम् आर्थीभावनावदेव वर्तते, तद् इदानीम् उच्यते। शाब्दीभावनापि अंशत्रयविशिष्टः। तत्र पुरुषप्रवृत्तिरूपा आर्थभावना भाव्यत्वेन अन्वेति। आर्थीभावनया स्वर्गादिः साधनीयः, शाब्दीभावनया आर्थीभावना साधनीया। कुतः शिष्ये प्रवृत्तिः भवतु इति कृत्वा खलु सः वदति, तर्हि तस्य आत्मनि यः अभिप्रायः वर्तते तेन अभिप्रायेण किं साध्यं, तत्र प्रवृत्तिः साध्या, नाम सः कार्यं कुर्यात्, आर्थिभावना साध्यं। पश्यतु, तत्र पुरुषप्रवृत्तिरूपा आर्थभावना भाव्यत्वेन अन्वेति। लिङ्ज्ञानम् अध्ययनावगतलिङ्गादिकं करणत्वेन अन्वेति। लिङ्ज्ञानम् अस्ति चेत् सः प्रवर्तते, अतः लिङ्ज्ञानं प्रवृत्तिं प्रति शाब्दीभावनायाः करणत्वेन अन्वेति। अर्थवादप्रतिपाद्य प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन अन्वेति। कदाचित् आलस्येन वयं यागादौ न प्रवर्तामहे चेत् अर्थवादवाक्यानि भवन्ति, तानि वाक्यानि यागस्य स्तुतिं कुर्वन्ति। एवं रीत्या अयं यागः उत्कृष्टः इति अर्थवादेन प्राशस्त्यं बुद्ध्वा कदाचित् प्रवृत्तिः जायते, अतः प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन अन्वेति। तत्र नाम इति कर्तव्यतात्वं नाम करण उपकारकत्वम् इति पठितम् अस्माभिः।
करणस्य यद् उपकरोति तदिति कर्तव्यता। पश्यतु, यागस्थले नाम ह्यः अस्माभिः पठितं पाकः करणं चेत् ओदनस्य पाके यद्यद् उपकारं करोति फूत्कारादि तत्सर्वम् इति कर्तव्यता इति उक्तम्। एवं यागः स्वर्गस्य करणं चेत् तस्य कृते यद्यद् उपकरोति, फोन् आगच्छति वा? यागस्य यद्यद् उपकरोति, यागस्य यद्यद् उपकरोति तत्सर्वं किमिति उच्यते? इति कर्तव्यता। प्रणयन समिदाधान इत्यादि सर्वम् इति कर्तव्यता इति उच्यते। तद्वत् लिङ्ज्ञानकरणं, शाब्दीभावनायाः लिङ्ज्ञानं करणं, तस्य उपकरोति किं? प्राशस्त्यज्ञानं। प्राशस्त्यज्ञानं पश्यतु, यः श्रुत्वा अनुतिष्ठति किल तस्य लिङ्ज्ञानम् अपेक्षितं। सः लिङ्ज्ञानं तस्य निकटे वर्तते चेत् सः वेदं दृष्ट्वा अनुष्ठानं करोति। कदाचित् अनुष्ठानं न जायते इति चिन्तयामः, तदानीं लिङ्ज्ञानम् अस्ति चेदपि कार्यं न सिद्धं भवति। अतः लिङ्ज्ञानम् अस्ति चेदपि प्रयोजनं नास्ति, कदाचित् प्रवृत्तिः न जायते इति कृत्वा अर्थवादः किं करोति? स्तुतिं करोति। स्तुतिं दृष्ट्वा तर्हि लिङ्ज्ञानेन प्रवर्तते। तर्हि लिङ्ज्ञानस्य उपकारं करोति प्राशस्त्यज्ञानम् इति। करणोपकारकत्वम् इति कर्तव्यतात्वं तत्र वर्तते। अस्तु, इति कर्तव्यता अर्थ किम्? किमस्ति अत्र? किं पठनीयम्? अर्थवादप्रतिपाद्य प्राशस्त्यज्ञानम् इति कर्तव्यतात्वेन अन्वयः। तत्र साङ्गवेदाध्येतारः पुरुषाः, पुरुषाः इत्यत्र अन्वयः। साङ्गवेदाध्येतारः कम अधीतव्याकरणनिगमनिरुक्तादिवशाद् व्युत्पत्तिमन्तः पुरुषाः। साङ्गवेदाध्ययनं ये कृतवन्तः ते वेदाङ्गव्याकरणनिगमादि निरुक्तादिकम् अपि पठन्ति। तद्वशात् तेषां व्युत्पत्तिः वर्तते। व्युत्पत्तिः नाम पदपदार्थज्ञानं। व्युत्पत्तिः नाम पदपदार्थज्ञानं। व्युत्पत्तिमन्तः नाम अर्थज्ञानवन्तः पुरुषाः अध्ययनगृहीत स्वाध्यायगतलिङ्गादिभिः। अध्ययनेन ग्रहणं जायते, वेदभागः कण्ठस्थो भवति। अध्ययनगृहीत स्वाध्यायगतलिङ्गवाक्यानि वर्तन्ते किल, तैः एवं तत्रैव लिङ्गवाक्य समीपे प्राशस्त्यबोधक अर्थवादवाक्यानि अपि वर्तन्ते। प्राशस्त्यज्ञानसचिवैः यागाद्यर्थं, यागाद्यर्थं नाम यागादिविषयं अर्थं, यागाद्यर्थं यागादिरूपं पुरुषार्थमित्यर्थः स्वकर्तव्यत्वेन बुद्ध्वा स्वकर्तव्यम् इति अवगत्य, नाम लिङ्ज्ञानम् अस्ति किल, अतः ते एवम् अवगच्छन्ति इदं मया कर्तव्यम् इति बुद्ध्वा यागादीन् अनुतिष्ठेयुः इति शाब्दभावनाबोधः। शाब्दभावनायाः बोधः जायते। अनुतिष्ठेयुः नाम अनुष्ठानं कुर्युः इत्यर्थः। अनुष्ठानं प्रवृत्तिः, अनुष्ठानं नाम प्रवृत्तिः खलु, यागे प्रवृत्तिः, प्रवृत्तिरेव साध्यं। तस्याः प्रवृत्तेः कारणत्वम् इति शाब्दिभावनायाम् अस्ति इति कृत्वा शाब्दिभावना प्रवर्तना, प्रवृत्तिकारणीभूता इति उच्यते। तेन पुरुषप्रवृत्तेः शब्दभावना भाव्यत्वम् अक्षतम्। तथा च शब्दभावना भाव्यत्वं प्रवर्तनासाध्यत्वं प्रवृत्तौ, प्रवृत्तिसाधनत्वं प्रवर्तनात्वम् इति परस्परं कार्यकारणभावः शाब्दिभावनायाः आर्थिभावनायाश्च वर्तते इति अस्ति। इतः परं कश्चन लघुविचारः वर्तते, पैराग्राफ् द्वयं, तद्विषये श्वः पश्यामः। शाब्दिभावना निरूपणं तु समाप्तं, कश्चन विशेषः वर्तते इति ग्रन्थकारः किञ्चित् कञ्चन विषयम् आरभते, तद्विषये श्वः पठामः। सूर्यनारायणं वन्दे देवीं